प्रातस्मरामि हृदि संस्फुरदात्मतत्त्वं सच्चित्सुखं परमहंस गतिं तुरीयं यस्वप्नजागर सुषुप्तमवैति नित्यं तद्ब्रह्म निष्कलमहं न च भूतसङ्गः। प्रातर्भजामि मनसा वचसामगम्यं वाचो विभान्ति निखिल यदनुग्रहेण यन्नेति नेति वचनै निगमावोचुः तं देवदेवमदमाच्युतमाहुरर्घ्यम् प्रातर्नमामि तमस परमार्कवर्णं पूर्णं सनातनपदं पुरुषोत्तमाख्यं यस्मिन्निदं जगदशेषमशेषमूर्तौ रज्ज्वाम्बुजङ्गम् इव प्रतिभासितं वै। श्लोकत्रयमिदं पुण्यं लोकत्रयविभूषणं प्रातःकाले पठेद्यस्तु स गच्छेत् परमं पदम्। ॐ शान्ति शान्ति शान्तिः।